श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीगुरुभ्योन्नमः श्रीमन्नारायणीयं याभै एडवदशकं श्रीमन्नारायणीयं सप्तपञ्चाशततमं दशकं प्रलम्बासुरवधा रामसख क्वापि दिने कामद कामदभगवन्गतो भवान् विपिनं सूनुभिरपि गोपानां देनुभिरभिसंमृतोलसद्वेषः रामसखक्वापि दिने कामद कामदभगवन्गतो भवान् विपिनं सूनुभिरपि गोपानाम् धेनुभिरभिसंमृतोलसद्वेषः सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैस्सह बालैः पाण्डीरगमागमो वटं क्रीडन् सन्दर्शयन् बलाया स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः बालैर्बाण्डीरकमागमो वटं क्रीडन् तावत् तावकनिधनस्पृहयालुर्गोपमूर्तिर हृदयालुः दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे तावक् तावकनिधनस्पृहयालुर्गोपमूर्तिरदयालुः दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे जानन् इव तेन समं निबद्धसौहार्द्र वटनिकटे पटुपशुपा व्याबद्धं द्वन्द्वयुद्धमारब्धाः जानन्नप्यविजानन् इव तेन समं निबद्धसौहार्दः वटनिकटे पटुपशुपा व्याबद्धं द्वन्द्वयुद्धमारब्धाः जानन्नप्यविजानन् अप्यविजानन् इव तेन समं निबद्धसौहार्दः वटनिकटे पटुपशुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्गन् बलभद्रकम्भवत्कमपि तद्बलभीरुं दैत्यं त्वद्बलगतमन्वमन्यथा भगवन् गोपान् विभज्य तन्वन् सङ्गं बलभद्रकं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगतमन्वमन्यथा भगवन् कल्पितविजेतृवहने समरे परयूथगं स्वदयिततरं श्रीदामानमधत्ताः पराजितो भक्तदासतां प्रथयन् कल्पि कल्पितविजेतृवहने समरे परयूथगं स्वदयिततरं श्रीदामानमधत्ताः पराजितो भक्तदासतां प्रथयन् कल्पितविजेतृवहने समरे परयूथगं स्वदयिततरं श्रीदामानमधत्ताः पराजितो भक्तदासथं प्र भक्तदासतां प्रथयन् एवं बहुषु विभूमन् बालेषु वहत्सु बाह्यमानेषु रामविजितः प्रलम्बो जहारतं दूरतो भवद्भीत्या एवं बहुषु विभूमन् बालेषु वहत्सुवाह्यमानेषु रामविजितः प्रलम्बो जहारतं विदूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितनगरिमभरि दैत्यस्वरूपमागात् यद्रूपात् स हि बलोऽपि चकितोऽभूत् त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे <coughs> दैत्यस्वरूपमागात् यद्रूपात् स हि बलोऽपि चकितोऽभूत् उच्छतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवानेन उच्छतया दैत्यतनोः त्वन्मुक् त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमृष्ट्या वृषदुष्टं सपदि हत्वा दानववीरं प्राप्तं बलिमालिलिङ्गिथप्रेम्णा तावन्मिलितोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः हत्वा दानववीरं प्राप्तं बलिमालिलिङ्गिथप्रेम्णा तावन्मिलितोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलं भुवनानां प्रालं निधनमेव मारचयन् कालं विहाय सद्यो लोलं बरुचे हरे हरे क्लेशान् आलम्बो प्रालं बं निधनमेव मारचयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान् नारायणाखिलगुरो भगवन् नमस्ते